ओम श्रीं श्रीं स्वाहा इदं महालक्ष्मी देवी। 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 महालक्ष्मी देवी यमे संतुष्टा भव, अस्माकं वरदा भव। यस्यार्थे कृतो होम तत्सन्ति वदतु। त्वं ब्रह्मा, त्वं विष्णु, त्वं रुद्र प्रजापति, त्वमेव जगतानाथ अग्निरूप नमस्तु। ॐ हस्ते पुष्पाञ्जलिं गृहीत्वा ॐ असासुरासे भवदङ्गवल्ले भासैव दासे कृतदोग्धसिन्धव मन्दस्मितैनेन्दितसारदेन्दो वन्दे अरविन्दा सरसुन्दरी त्वां। मा सरस्वती देवी, तव चरणे भक्ति ध्यान पुष्पांजलि समर्पयामि। ओम तव गान सरस्वती बाजे बाजिनीमती जग्गमटुदी अवसुदिया स्वाहा। इदं सरस्वती देवी नमः। ओम तव गान सरस्वती बाजे बाजिनीमती जग्गमटुदी अवसुदिया स्वाहा। इदं सरस्वती देवी नमः। ओम तव गान सरस्वती बाजे बाजिनीमती जग्गमटुदी अवसुदिया स्वाहा। इदं सरस्वती देवी नमः। ओम तव गान सरस्वती बाजे बाजिनीमती जग्गमटुदी अवसुदिया स्वाहा। इदं सरस्वती देवी नमः। ओम तव गान सरस्वती बाजे बाजिनीमती जग्गमटुदी अवसुदिया स्वाहा। इदं सरस्वती देवी नमः। ओम तव गान सरस्वती बाजे बाजिनीमती।